नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। षड्विंशतितमः श्लोकः विष्णुसहस्रनाम चर्चा। रुद्रो बहुशिरा बभ्रुर्विश्वयोनिषु चिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः इति श्लोके चर्चा कर्तव्या। गतदिने तत्र कथमं नाम अस्ति इदं चतुर्दशाधिक एकशततमः तमं नाम चतुर्दशाधिक एकशततमः नाम सहस्रनामसु सो नामों में तत्र 114th नेम् इति अस्ति। अहं किमपि कार्यम् आगतम् अतः कार्यात् मध्ये उत्थितवान्। अत्र बहु जलं किं स्रवति गृहस्य पृष्ठे, अतः तस्य प्रतिबन्धनार्थम् अहं निर्गतः अस्मि। अतः चलन् वदामि। यदा एतत् कार्यं समापयामि जलप्रतिबन्धनं यदि करोमि तर्हि पुनः वक्तुं शक्नोमि। गतदिने वृषकर्मा वृषाकृतिः इति विषये चर्चितम् आसीत् खलु। वृषकर्मा वृषाकृतिः इति विषये तत्र आम्। किमपि भवती किमपि वक्तुम् इच्छति वा? न पुण्डरीकाक्षो तत्र आदौपि आगच्छत् पुण्डरीक इत्युक्ते कमल अ, पुण्डरीक इत्युक्ते सर्व कमल यदा किं तस्य भवति खलु तर्हि एवं अ, उद्घाटन भवति कमलस्य अ, तर्हि सर्व अन्यपुष्पस्य अ, किं गर्व नश्यति खण्डनं करोति अ। पुण्डरीक। ओहो, पुण्डरीक इति शब्दस्य अर्थः आम्। एवमासीत्। हा, तर्हि पूर्वम् आगतं पुण्डरीकः इत्युक्ते एकं पुण्डरीक शब्दः। पुण्डरीकाक्षः एवम् आगत खलु अग्रे। अ, अ। पूर्वे तदा एवं चर्चितवान्। तत्र पुण्डति अन्यपुष्पाणि गर्वं चूर्णीकरोति इति पुण्डरीकः। आम्। अन्येषु पुष्पाणां अन्य अन्यपुष्पाणां गर्वं चूर्णीकरोति पुण्डति इति आम्। पुण्डरीकम्। आम्। तत्र अष्टमश्लोक आसीत् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षं स्तवेर्चे नरः सदा। तत्र आसीत् पुण्डरीकाक्ष। तत्र अस्माभिः दृष्टमासीत्। हम्म। तर्हि पुण्डरीकम् अन्यानि पुष्पाणि पुण्डयति इति पुण्डरीकम्। अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः इति विषये तत्र दृष्टं। पुनः स्मरणं भवत्या कृतम् इति सम्यक् अस्ति। अहं विस्मृतवान् एतत् सर्वं। हम्म। अन्येषां यदा तत्र भगवदानन्दस्य प्रभावः भवति, यदा भगवदानन्दं प्रकाशितं भवति तदा अन्येषाम् आनन्दानां तत्र गर्वं चूर्णयति इति सः आनन्दः इति। पुण्डरीकाक्षः तस्य नेत्रमपि तस्य नेत्रसौन्दर्यं सर्वविधसौन्दर्यं चूर्णीकरोति, सर्वविधसौन्दर्यस्य गर्वं चूर्णीकरोति, पुण्डति इति पुण्डरीकाक्षः इत्यपि अस्ति। अथवा कमलवद् सः किं सुलोचनः अस्ति इति। कमलवत् नेत्रेषु आनन्ददायकः अस्ति इति
चर्चितम्। अधुना षड्विंशतितमः श्लोकः। रुद्रः बहुशिराः बभ्रुः विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतः स्थाणुः वरारोहः महातपाः। केचन परिचिताः शब्दाः सन्ति, यथा रुद्रः परिचितः अस्ति, बहुश्रुतः शब्दः। बहुशिराः, बहु शिरसः, बहुत सारे सिर हैं, एवं शिराः सामान्यतया एवं ज्ञायते। बभ्रुः, बभ्रुः इति श्रुतमस्ति वा पूर्वं नाम? न नास्ति। न विश्वयोनिः इति, विश्वस्य योनिः, विश्व के कारण। शुचिश्रवाः, शुचिः, शुचिश्रवः, श्रव न तथा परिचितं नास्ति। अमृतः इति परिचितं, शाश्वतः परिचितमस्ति। स्थाणुः पूर्वं श्रुतमस्ति, स्थाणुः इति मया श्रुतं। वरारः, वरारोहः, वरारोहः न श्रुतं। महातपाः, महातपः यस्य, बहु तपः यस्य इति महातपः। अधुना रुद्रः इति विषये पश्यामः। तत्र रुद्रः इति शृणुमः चेत् मम स्मरणे किम् आगच्छति? प्रथमतया ईश्वरस्य किम् एकं रूपं, रुद्ररूपम् इति यदुच्यते तत् स्मरणे आगच्छति। अथवा एकादश रुद्राः इति श्रूयते। एकादश रुद्रों के बारे में सुने हैं। तत्र के ते एकादश रुद्राः इत्यादि न जानामि। रुद्र इति शब्दः किं वदति? वो शब्द क्या बोल रहा है? रोदति एवं वा? रोदयति इति वा? अन्यों को रुलाता है। रोदयति इति रुद, रोदयति इति रुद्रः, रुलाने वाला। हाँ। रोदयति रुद्रः, रोदयति इति रुदनीच। आदित्यपत्रवृक्षः, आदित्यपत्रवृक्षः, आदित्यपत्रवृक्ष को रुद्र कहते हैं इति राजनिघण्टः। शिवः यथा महाभारते त्रिजटश्चीरवासाश्च रुद्रसेनापतिर्विभुः इति त्रिजटा श्रीवास रुद्रः गणदेवता विशेषः इति एकः गणदेवता विशेषः इति अमरकोशे अस्ति। अयम् अग्निमूर्तिः, अग्नि के मूर्ति है। यथा रुद्राय अग्निमूर्तये नमः इति, अग्निमूर्ति इति तिथ्यादितत्वे शिवपूजा पद्धतिः। स च ब्राह्मणः क्रोधरूपः, वो क्रोधरूपः। सृष्टिकाले भ्रूमध्य भ्रूमध्यात् जातः, सृष्टि काल में भ्रू के मध्य भाग से उत्पन्न है। भ्रूमध्यात् जातः। स च ब्राह्मणः क्रोधरूपः सृष्टिकाले भ्रूमध्यात् जातः। तत्सृष्टः भूतप्रेतपिशाचादिः तेन एतत् सर्वं सृष्टमस्ति रुद्रेण इति एकम्। इत्युक्ते केवलं शिवस्य विषये न उच्यते, भिन्नभिन्नस्वरूपं रुद्रशब्दस्य भिन्नभिन्नप्रयोगेषु एवमेवम् अस्ति इति। रुद्रः इत्युक्ते क्रोधरूपः ब्राह्मणः एकः अस्ति। भ्रूमध्य से वो उत्पन्न होता है, वो क्रोध रूप ब्राह्मण। तेन भूत प्रेत पिशाचादिः तत्सृष्टः, तत्सृष्टः उससे सृष्ट है ये सब। अयमेव अंते संहार करता, यही अंत में संहार करने वाला है। इति
भागवतम, भागवते एवं अस्ति। अथैकादश रुद्र नामानि यथा, एकादश रुद्रों का नाम ऐसा है। अजः, यस्य जन्म नास्ति सः अजः। एकपात्, एकपात् हम न जानामि सम्यक्। अहिब्र अहिब्रघ्नः, अहिब्रघ्नः, पिनाकी, अपराजितः, त्र्यस्वकः, एवं किमस्ति, अन्यापदेश विनिवेश, अन्यापदेश विनिवेश विदग्ध बुद्धिः, श्री बुद्धि श्रीभा श्रीभावसिंह नरसिंह नियोग योगात् संपादितो विविध भाव विकास भाजां प्रीत्यै भृशं भवतु भाविलासा भावविलास एषः इति। अस्तु, त्र्यम्बकः इति। पुनः तदनन्तरं सद्गुणानां समुद्रेण रुद्रेण ग्रथिता गुणैः। रुद्र शब्द का प्रयोग ऐसा है, सद्गुणानाम समुद्रेण रुद्रेण, सद्गुणों के समुद्र के रुद्र से। कंठस्था श्लोक श्लोक मालेयम केशाम न कुरुते श्रीम। यह श्लोक माला कंठस्थ हो गए तो किसको क्लेश, किसको श्रेय नहीं मिलता है। विद्या विद्या विलास पुत्रस्य न्याय वाचस्पतेरियं काव्यालाप काव्यालाप विदग्धानां मुदं निर्मातु निर्मितिः इति रुद्र विषये एवमस्ति। तत्र अमरकोशः इति ग्रन्थे रुद्र शब्दस्य पर्यायवाची शब्दाः सन्ति। रुद्र शब्द के पर्यायवाची शब्द है आदित्य शंभुरीश, विश्ववस्। हाँ? क्षम्यताम्, आदित्य, आदित्य विश्ववस्, तुषिता भास्वरानिलाः, हाँ, महाराजिकसाध्याश्च रुद्राश्च गणदेवताः। ओ रुद्राश्च गणदेवता इति। गणदेवतानां तत्र एवमस्ति। पुनः तत्र शिवस्य विषये यदा आगच्छति तदा एवं श्लोकः अस्ति। शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः ईश्वरः शर्व ईशानः शङ्करः चन्द्रशेखरः भूतेशः खण्डपरशुः गिरीश गिरिशमृडः मृत्युञ्जय मृत्युञ्जय यः कृत्तिवासः पिनाकी प्रमथाधिपः प्रमथ। उग्र, हाँ, उग्रः कपर्दिन् श्रीकण्ठ शितिकण्ठ कपालभृत् वामदेव महादेव विरूपाक्ष त्रिलोचनः। बहूनि नामानि सन्ति अमरकोशे एव। कृशानुरेतः सर्वज्ञ धूर्जटी नीललोहित हर स्मरहर भर्ग त्र्यम्बकः त्रिपुरान्तकः गंगाधरः अंधरिपुः क्रतुध्वंस वृषध्वजः व्योमकेश भवभीम स्थाणुरुद्र उमापतिः। एवं किञ्चित् दीर्घमेव अस्ति। अहिर्बुद्ध्यः अष्टमूर्तिः गजारि महानटः अज अज शिपिविष्ट नीलकण्ठ वृषाकपिः इत्येवं बहूनि नामानि सन्ति। तर्हि रुद्र इति शिवमूर्ति भेदे, शिव के एक मूर्ति भेद में रुद्र है। तस्य सोरो सह अरोदीत, यद अरोदीत तत् रुद्रस्य रुद्रत्वम्। श्रुत्युक्ते, श्रुति का, श्रुति में तत्र वेदेषु एवं अस्ति। सः अरोदीत यद अरोदीत तत् रुद्रस्य रुद्रत्वम्। वो उसने रुलाया, हम्म, जिसने रुलाया वह रुद्र का रुद्रत्व ही है।
तत् रुद्रस्य रुद्रत्वमेव अस्ति। वह्नौ अग्नि में भी रुद्रत्व। अजैकपादर्हि अजैकपादर्हि हि बुध्नो विरूपाक्षः सुरेश्वरः जयन्तो बहुरूपश्च यस्वकेऽप्यराजितः वैवस्वतश्च सवित्रो हरे रुद्रा इति स्मृताः। वह्नि अग्नि के लिए ये नाम है। इत्युक्तेषु एकादशपु शिवमूर्तिभेदेषु एकादशेषु शिवमूर्तिभेदेषु नमस्ते रुद्राय मन्यवे रुद्र नमस्ते रुद्रमन्यवे उतो तैषवे नमः इति रुद्र तत्र आगच्छति। रुद्रमन्यवे मन्युः इति क्रोधः इत्यपि इत्यादिषु। पुनः रुद्र गणेशु रुद्रगण में एकादश संख्यायां 11 संख्या में भी रुद्र कहते हैं। यथा एकादश इति वक्तुं रुद्रः रुद्राः इति वदन्ति। आर्द्रा नक्षत्रे च रुद्रशब्दस्य प्रयोगः एवमेवं श्रूयते। तर्हि रोदयति इति रुद्रः इति वयं स्वीकुर्मः। तत्र एषः किमर्थं रोदयति, विष्णुः रोदयति। एकवारम् अत्र श्लोकभाष्यं पठामि। संहारकाले प्रजाः संहरन् रोदयति इति रुद्रः। संहार काल में प्रजाओं को संहार करते हुए रुलाता है रुद्रः। रुदं राति ददाति वा रूर्दुःखं। रुदं राति ददातीति वा। रू को देता है या हाँ, रू को देता है, इसीलिए रुद्र। राति इत्युक्ते आनयति इति, ले आता है। ऐसा तेलुगु भाषायां रा इत्युक्ते आगच्छ इति अस्ति खलु। रुदं राति इत्युक्ते तत्र दुःखम् आनयति इति, दुःखकारणम् इति। दुःख को ले आता है, लेकर देता है रुद्रः इति। रूः दुःखं। रूः इति शब्दस्य अर्थः दुःखं। दुःखं राति दुःखकारणं वा। द्रावयतीति वा। द्रावयति रूः द्रावयतीति वा रुद्रः। द्रावणाद्वापि रुद्रः। रोदनात् द्रावणाद्वापि रुद्र इत्युच्यते। रोदनात् इत्युक्ते रुलाने के कारण, द्रावणात् इत्युक्ते दूरीकरोति, द्रवित कर देता है, दुख को द्रवित करता है, रुलाता है। ये दोनों अर्थ में रुद्र रोदनात् द्रावणाद्वापि रुद्र इत्युच्यते। रुर्दुःखं दुःखहेतुं वा। रुर्दुःखं रुः इत्युक्ते दुःखं, दुःखहेतुं वा। तद द्रावयति यः प्रभु, उसको जो द्रवित करता है। रुर्दुःखं दुःखहेतुं वा तद द्रावयति यः प्रभु रुद्र इत्युच्यते। तस्मात् शिवः परम कारणम। शिव ही रुद्र कहा जाता है इति शिवपुराण वचनात्। एवं शिवपुराणे वचनमस्ति। पुनः एवं तत्र रुद्रः इति विषये एतद् आगच्छति। अत्रैव अस्ति खलु, तत्र मूलतत्त्वं यदस्ति तत्तु एतदेव तत्त्वमस्ति। परञ्ज्योतिः, परं धाम, पवित्रं, परमपवित्रं यत्किमपि अस्ति तस्यैव नानारूपाणि नाना नामानि सन्ति इति स्पष्टं भवति। तत्र तत्र कः रोदयति अस्मान्, कौन रुलाता है, अथवा कः रोदति, कौन रोता है, कः रोदति इति पश्यामः चेत्
कः भक्तः एव रोदति? रोदति आ? भक्तः एव रोदति खलु भक्तः भगवान रोदति। के नाम से। समग्ररूपेण पश्यामः चेत् यः भक्तः तु रोदति दुःखेन, तत्र सम्पूर्णजीविषु पश्यामः दुःखेन आर्ताः रोदन्ति इति। दुःख से आर्त लोग रोते हैं। एतद्विषये कथं चिन्तनीयमस्ति? रुद्रः इति विषये किमपि अन्यत् किमपि लभ्यते वा? एकवारं पश्यामि श्लोकम् अथवा एकवारं पश्यामः चेत् स्पष्टं भवति। स्तोत्रं किमपि अस्ति वा रुद्रस्य इत्यपि पश्यामि। राति पूर्वम् उक्तं भवान् राति इत्युक्ते रादाने शनाने श्रीमद्भागवतान्तर्गतं रुद्रगीतम् इति अस्ति। भागवते विद्यमानं रुद्रगीतं। मैत्रेय उवाच विजिताश्वोऽधिराजासीत् पृथुपुत्रः पृथुश्रवाः यवीयेभ्यो ददात् काष्ठा भ्रातृभ्यो भ्रातृवत्सलः हर्यक्षादि शतप्राचीं धूम्रकेशाय दक्षिणां प्रतीचिं वृक्षसंज्ञाय तुर्यां द्रविणसे विभुः। तत्र रुद्रगीतम् इति किमर्थम् एतत् प्रसिद्धम्? रुद्रकवचम् इति स्कन्दपुराणे अस्ति। अथ श्रीरुद्रकवचस्तोत्र दूर्वासा ऋषिः। ओहो, एतस्य रुद्रकवचस्तोत्रस्य ऋषिः दूर्वासः। अनुष्टुप् छन्दः। रुद्रो देवता इति। शान्तं पद्मासनस्थं शान्तं शशिधरमुकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुमभयदं दक्षे दक्षभागे वहन्तम् इत्युक्ते शान्तं तस्य रुद्रस्य वर्णनं कथमस्ति, ध्यानं कथं करणीयम्, उस रुद्र का ध्यान कैसे करना है। शांतम, शान्तः अस्ति। पद्मासनस्थं, पद्मासने स्थितः। शशिधर मकुटं, तस्य मुकुटे शशिः अस्ति इत्युक्ते सः सर्वदा शान्तः। पुनः सः शीतलं, तस्य समीपं भवामः चेत् तत् मधुरशीतलं तत्र ददाति। पञ्चवक्त्रं, पञ्चवक्त्रम् इत्युक्ते वक्त्रम् इत्युक्ते मुखं, मुख पञ्चमुखम् इति अस्ति वा? किमर्थम्? आम् हा तेषां पञ्चमुखम् अस्ति। कस्य? रुद्र शङ्करस्य क- क- कथं पञ्चमुखम् इति तस्य वर्णनं कथं भवति? किमर्थम् एवं वदन्ति? कुत्रापि श्रुतमस्ति वा किमपि? हा तेषां वर्णनं समये एवम् अस्ति भवति अस्तु, पञ्चमुखम्। पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुम् अभयदम्। अभयदं शूलं वज्रं च खड्गं परशुम् अभयदं दक्षे भागे वहन्तं नागं पाशं च घण्टां प्रलयहुतवहम्। चाङ्कुशं वामभागे नानालङ्कारयुक्तं स्फटिकमणिनिभं नौमि सदाशिवाख्यं पार्वतीशं नमामि इति। प्रणम्य शिरसा देवं स्वयंभू परमेश्वरं रुद्रो मे जाग्रतः पातु पार्श्वौ हरस्तथा शिरो मे ईश्वरः पातु ललाटं नीललोहितः इत्युक्ते नाभिं कटिं च वक्षं च पातु। सन्ध्यायां राजभवने विरूपाक्षस्तु पातु माम्। त्राहि त्राहि महादेव त्राहि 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 मय। एवम् एतादृशं तत्र स्कन्दपुराणे अस्ति। पुनः
रुद्रद्वादशनामस्तोत्रम् इति अस्ति। तत्र किमस्ति 12 नाम इत्युक्ते प्रथमं तु महादेवं, द्वितीयं तु एवमस्ति शिवरुद्राष्टकम् इति किमपि अस्ति। नमामि शमीशाननिर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहं। तुलसीदासः इति अस्ति अत्र। श्रीगोस्वामी तुलसीदासकृतं रुद्राष्टकम् इति। ओहो, संस्कृते अपि ते तुलसीदासः संस्कृतज्ञः, उत्तमसंस्कृतज्ञः आसीत्। सः यदा तत्र किं सः संस्कृतं विहाय रामचरितमानसम् इति अन्यभाषायां यदा लिखितवान्, केचन पण्डिताः तस्मै तत्र किं संस्कृतेन लेखनीयम् इति आग्रहं कृतवन्तः इति श्रुतवान्। किन्तु तेषां कार्यं तु महत्तरमस्ति। तेषां सामर्थ्यं तु आसीत्, सामर्थ्यतोथा, किन्तु करुणया प्रजा तत्र सर्वेषां लाभार्थं तथा ते कृतवन्तः। ओ, एतत् तुलसीदासेन रचितम् इति श्रुत्वा तुषाद्रिसङ्काशगौरं गभीरं मनोभूतकोटिप्रभा श्रीशरीरं स्फुरन्मौलि कल्लोलिनी चारुगङ्गा लसद्भालबालेन्दुकण्ठे भुजङ्गा चलत्कुण्डम् एवं तत्र प्रचण्ड एवं रुद्राष्टकम् इति अस्ति। सर्वसिद्धिप्रद कवचम् इति। एवं रुद्रा विषये रुद्राध्यायस्तुतिः। आपाताल नभस्थलान्तभुवन ब्रह्माण्डमालिस्फुरज्योतिस्फाटिक लिङ्गमौलिविलसत्पूर्णे रुद्रानुवाकाञ्जपन्। ओहो, रुद्रा वीरभद्र अद्रीने। एवं रुद्र इति विषये अस्माकं कृते एतादृश सूक्तानि लभ्यन्ते। परिणो रुद्रस्य हेतिर्वृणत्तु परित्वेषस्य दुर्मतिरघायो इति रुद्रसूक्तम् इति अस्ति। मन्त्राः सन्ति। केचन रोदयति, यः वयमपि दुःखेन अपि यदि रुदामः, रोदनेन कदाचित् किञ्चित् ज्ञानमपि भवति। दुःखं यदि वयं प्राप्नुमः, तावत्पर्यन्तम् अस्माकं मोह न नश्यति। हमारा मोह नष्ट नहीं होता। मोहस्य नाशार्थं दुःखमेव, कष्टमेव औषधमस्ति। यावत्पर्यन्तं मोह भवति, दुःखं न भवति, तावत्पर्यन्तं रागः द्वेषः इत्यादि अनुवर्तते। राग द्वेष कंटिन्यू होता ही रहता है। यदि कञ्चित् पुरुषं व्रथा तत्र द्विषिमि द्विषिमि इति प्रयोगः सम्यक् अस्ति वा? द्वेषं करोमि व्रथा द्विषिमि, तावत्पर्यन्तं द्वेषः भवति, यावत्पर्यन्तं मह्यं दुःखं न भवति। जब तक मुझे दुःख नहीं होता है, दो प्रकार के दुःख होता है। यदा वृथा द्वेषः भवति, किसी वस्तु या व्यक्ति के ऊपर वृथा द्वेष होता है, तो दो प्रकार के दुःख होते हैं। एकं तु तेन सह द्वेषेण कलहेन दुःखं भवति, कलह से तस्य आघातेन दुःखं भवति एकं। नो चेत् किमपि सद्विषयद्वेषेण किमपि सत्प्राप्तिः न भवति खलु। कुछ अच्छा मिलना था, वो किसी अच्छे चीजों के द्वेष के लिए वो नहीं मिल पा रहा है, ये ज्ञात हो गया। तर्हि किमपि उत्तमस्य अप्राप्तिना, द्वेषेण किमपि उत्तमं न प्राप्यते, तदा दुःखम् आगच्छति, तब दुःख आता है। द्वयमपि अपेक्षते खलु। द्वेषत्यागार्थं कष्टं दुःखम् अपेक्षते।
रागत्यागार्थमपि कष्टं दुःखम् अपेक्षते इत्यपि अस्ति। यदि चोरस्य चौर्यकार्येण तस्य गृहं चलति, सर्वेपि गृहे सन्तुष्टाः सन्ति, तर्हि सः चौर्यकार्येण रागं सः प्राप्नोति। राजा तो सर्वहितं चिन्तयति, सर्वेषां हितं चिन्तयति, सभी के हित को चाहता है राजा। तर्हि सर्वेषां हितचिन्तको भूत्वा किमर्थं चोरं दण्डयति इति चेत् तस्यापि हितमेव चिन्तयति। यदि दुष्टकार्ये तस्य मोहः अस्ति, तत्तु दुःखेनैव निवर्तनं भवति खलु इति एकम्। पुनः तावदेव नास्ति, अज्ञानं अधुना वृक्षच्छेदनम् अथवा एतेन बहु अनुकूलताः सन्ति। वृक्षकर्तनं तेन बहुविधलाभाः सन्ति, फर्निचर् भवति। केवलं तावदेव नास्ति, बृहत् बृहत् फैक्ट्री मध्ये तस्य उपयोगः भवति। पेपर् इत्यादि निर्माणार्थं भवति, अथवा भवननिर्माणार्थं स्थानावकाशानि लभ्यन्ते इत्यादि इत्यादि विचिन्त्य तत्र वृक्षकर्तनम् इति भवति। तत्र अन्यस्य विषये मोहः अस्ति अस्माकं किमपि आधुनिक तत्र अभिवृद्धिः इति विषये मोहः यदस्ति, तत्तु एतादृशदुःखेन रुद्ररूपम् इति वदन्ति खलु, प्रकृतिविकोपः, प्रकृति रुद्ररूपं प्राप्नोति इति। तर्हि दुःखं यदा आगच्छति तदा मोहः निर्गच्छति। एवमेव यदा तत्र गृहे अपि बन्धुषु अपि बहु मोहः भवति, बहु मोहः भवति, यदा तेषां किमपि तत्र वियोगः भवति, अथवा ते दुष्टाः यदि भवन्ति, दुष्ट बान्धवाः, दुष्ट गृहेषु एव अस्माकं प्रियजनाः एव अथवा समीपे विद्यमानाः एव यदा कदा दुष्टाः भवन्ति, तदा दुःखं प्राप्यते। यावत् पर्यन्तं दुःखं प्राप्तव्यं तावत् पर्यन्तं दुःखम् अनुभोक्तव्यमेव भवति। यथा कदाचित् बहु जीवनपर्यन्तं दुष्टकार्यं कृतं, तत्र गृहे कश्चन पुत्रः, सन्तानं किमपि आगतं, तत्तु जीवनपर्यन्तं दुःखं ददाति, तादृशमपि भवति, वैसे भी होता है। तर्हि दुःखं तावत् भोक्तव्यं। किमर्थं भोक्तव्यं? तत्र रुद्रः रोदयति इति, रुद्रः किमर्थं? मोहं नाशयति, दूरीकरोति इति। तर्हि अस्माकं कृते रुद्रः इत्यस्य किमर्थं वयम् आराधनं कर्तव्यं? सः तु रोदयति खलु इति चेत् रोदनम् आवश्यकं, दुःखेन वा रोदनं भवतु, अथवा कष्टेन रोदनं भवति। अस्माकं कर्म अस्ति, तर्हि तत् स्वीकर्तव्यमस्ति। पुनः अस्माकं श्रेयसः निमित्तं सः रोदयति। यदि अस्माकं पुरतः लघु बालकः यदा भवति, छोटा बच्चा जब हम रहते हैं, लघु बालकाः यदा भवामः, मम प्रीतिः किमपि क्रीडायाम् अस्ति इति चिन्तयामि, केवलं क्रीडायाम् अस्ति, लघु क्रीडायां। तत्र भोजनं विना तत्र किं न भवति, पोषणं न भवति भोजनं विना, अथवा तदपेक्षया तत्र क्रीडनकं किमपि टाय् अस्ति, क्रीडनकम् अस्ति, तदपेक्षया किमपि उत्तमं वस्तु मातुः समीपे अस्ति, माता के पास है, किमपि खाद्यं वा किमपि अस्ति। माता बालकम् आह्वयति, आगच्छतु भोः, विशिष्टं वस्तु भवते ददामि इति। तदा तेन बालकेन हस्ते विद्यमानं क्रीडनकं त्यक्त्वा आगन्तव्यं भवति, तत् त्यक्त्वा आगन्तव्यं। किन्तु तस्य मोहः लघु क्रीडनके भवति,
तदपेक्षया सुखदं किमपि अस्ति मातुः समीपे, तथापि सः न अंगीकरोति मोहवशात्। मोह के कारण उसी खिलौने को लेकर बैठा है। तत् त्यक्त्वा गन्तुं तस्य इच्छा नास्ति। किमपि उत्कृष्टम् अस्ति, तस्य ज्ञानं नास्ति। एतत् त्यक्त्वा गच्छति चेत् ज्ञानं भवति। तथैव अस्माकं जगति बहुषु विषयेषु मोहः भवति, कामः भवति, क्रोधः भवति, लोभः, मोहः इत्यादि यत् भवति, तस्य निवारणं कर्तुं परिचयं ददाति कश्चन। एतस्यापेक्षया सुखमस्ति, एतत्तु शाश्वतं सुखं नास्ति, ये शाश्वत सुख नहीं है। केवलं अहं तत्र मम मोहः बनाना चिप्स् मध्ये बहु आसीत्। बनाना चिप्स् अस्ति खलु, मम बहु मोहः। अहं मम विद्यालये कालेज् मध्ये प्रतिनित्यं तदर्थं धनव्ययं करोमि स्म। 10 20 रूप्यकाणि दत्वा बनाना चिप्स् स्वीकृत्य आगच्छामि स्म। तस्य कथम् इत्युक्ते एकं चिप्स् खादामि, यावत् पर्यन्तं तत् मुखे भवति तावत् पर्यन्तमेव किञ्चित् सुखं भवति, थोड़ा सुख होता है। तद् अग्रिमक्षणे इतोपि द्वितीयं स्वीकर्तुं मनः भवति। यावत् पर्यन्तं द्वितीयं न स्वीकरोमि, दूसरा चिप्स् नहीं लूंगा, तावत् पर्यन्तं सुखं नास्ति। स्थापयामि, किञ्चित् सुखमिव भासते। यदि चिप्स् सर्वं समाप्यते, सुखं सर्वं समाप्तम्। यावत् पर्यन्तं चिप्स् हस्ते भवति इत्युक्ते चिप्स् विषये मोहः। यावत् पर्यन्तं मुखे चिप्स् भवति तावत् पर्यन्तं किञ्चित् सुखं। यदा चिप्स् सर्वं समाप्तं तर्हि सुखमपि तस्य भोजनस्य समाप्तं, तृप्तिः समाप्ता। इतोपि आवश्यकम् इति भासते। तर्हि तथा अस्माकं मोहः तत्र निरन्तरं भवति, अशाश्वतम् इति जानीमः, मोहः भवति। तर्हि मोहेन निवर्तनं कथं करणीयम् इति चेत् कश्चन रुद्रः अपेक्षते। रुलाने वाला कोई चाहिए। अह, यदि रुद्रः नास्ति, दुःखं नास्ति, कष्टं नास्ति, तर्हि तस्य त्यागं कर्तव्यम् इति कदापि न ज्ञायते। किमर्थं? मोहः तथा अस्ति। यावत् तत्र मोहः भवति तावत् दुःखं भवति इति। दुःखस्य कारणं तत्र मोहः एव इति वदन्ति खलु। दुःखस्य मूलमस्ति मोहः इति। मोह दुःख का मूल है। तर्हि मोहनाशार्थं रुद्रः, रुलाने वाला रुद्र जरूर चाहिए। सः रोदयति इति एव नास्ति, सः किं रुहु दुःखं द्रावयति, दुःख को द्रवित भी वो करता है। इत्युक्ते दुःखं दुःखमेव दुःखं नास्ति, दुःख दुःख नहीं है। दुःख कारणं दुःखमस्ति, मोहः एव दुःखमस्ति। अस्माकं जगति अ, मोहः एव दुःखमस्ति। जगत में विद्यमान मोह ही दुःख है। अथवा जगति सुखेन भवामि इत्येव दुःखमस्ति। इस दुनिया में सुख ढूंढना ही दुःख है। एतस्मिन् जगति अशाश्वतं सुखम् अन्विषन् निरन्तरं चलामः, किञ्चित् किञ्चित् सुखानुभवं जगति कुर्मः, तदेव दुःखमस्ति। किमर्थं? सुखं नश्यति इति एकं। पुनः सुखं पूर्णं नास्ति, समग्रं सुखं नास्ति, पूर्णसुखं नास्ति इत्येव दुःखमस्ति। तर्हि निरन्तरं दुःखम् अस्मिन् जगति अस्ति, तथापि अत्र सुखमस्ति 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 इति वयं जगति सुखमस्ति इति कल्पयामः। तस्य निवारणार्थमेव रुद्रः आविर्भवति। दुःखं सः रोदयति, संहारकाले प्रजाः संहरन् रोदयति। संहार काल में प्रजा को संहार करते हुए रुलाता है। संहारः इत्युक्ते किम् अस्ति? संहारः इत्युक्ते
लयं करोति इति, लय कर देना, जहां हम थे वहां भेज देना। स्वस्थानम गामयति, खुद के स्थान को ले जाता है। लयं करोति, लय करता है। संहारः इत्युक्ते नाश कर लेता है। एवं नास्ति, अस्माकं मनोबुद्धिः तत्र पूर्वं लयं करोति। यदि कार्यं कृत्वा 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 श्रमः एव न भवति, तर्हि निद्रापि नागच्छति। निरन्तरं कार्यं करोति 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 करोति, तर्हि निद्रा एव नास्ति, रुद्रः एव नास्ति। रुद्रः इत्युक्ते रोदयति, अयो मम हस्तपादवेदना भवति, अथवा केवलं कार्यं कृत्वा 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 श्रान्तता भवति, प्रत्येकम् अङ्गं रोदयति, अलग अलग अंग को रुलाता है, रोदयति। तर्हि भिन्न भिन्न अंगं रोदनं कारयित्वा तदा एव निद्रां कर्तुं तत्र अवसरः लभ्यते खलु। नो चेत् रोदनमेव नास्ति, हाथ पैर दर्द ही नहीं करता है, निरन्तरं कार्यं करोति, तर्हि नष्टं भवति, शीघ्रमेव नष्टं भवति, जल्दी ही नष्ट हो जाता है। किन्तु तस्य सार्थक्यं प्राप्तुम्, एतस्य शरीरस्य सार्थक्यं प्राप्तव्यं, शीघ्रम् एतत् सर्वं न नष्टं न भवितव्यम्। अतः यद्यत् कर्तव्यं तत् सर्वं कर्तुं सः मध्ये मध्ये शरीरं रोदयति, पीडयति। अ, तदपि आवश्यकमेव इति। रुद्रः इति विषये यथाशक्ति चिन्तितमस्ति। समयः अपि समाप्तः अद्यतनचर्चायाः। तर्हि रुद्रः कः अस्ति? विष्णुः एव रुद्रः, रुद्रः एव विष्णुः, शिवः एव विष्णुः, विष्णुः एव शिवः, तस्यैव नानारूपम् इति। तदेव आरंभे वयं पठितवन्तः खलु, 10 नामापराधाः इति। 10 नामापराध होते हैं, उसके साथ हम नाम जप करते हैं तो कोई लाभ नहीं। नाम जपम, तत्र सहस्र नाम जपम वयं कुर्वन्तः स्मः। विष्णु सहस्र नाम इति अस्ति। सहस्र सहस्र नाम जपम कुर्मः, किन्तु 10 नाम अपराधं कुर्मः, तर्हि को लाभः? सन्निंदा, अच्छे विषय का, अच्छे व्यक्ति का, अच्छे विषय का, अच्छे स्थान का, किसी भी अच्छे पदार्थ का निंदा करना, निंदा, सन्निंदा, सज्जनानां निंदा। अथवा दुर्जनेषु अपि किंचित सत्वं भवति, दुर्जनों में भी कुछ सद्विषय, सद्विचार, सद्व्यक्तित्व कुछ कुछ होते हैं, किंचित किंचित भवति, तस्यापि निंदां कुर्मः। तर्हि सन्निंदा। असति नाम वैभव कहा, कथा, असत लोगों में नाम की वैभव का गान सुनाना, असत लोगों के अंदर। श्री शेष और भेदधी, श्रीश और ईश दोनों में भेद बुद्धि रखना, ये भी नामापराध है। श्रीशः इत्युक्ते विष्णुः, ईशः इत्युक्ते शिवः, द्वयोः मध्ये भेदबुद्धिः यदि अस्ति, तत्र भेदबुद्धिः इत्युक्ते ईश्वरः कनिष्ठः, विष्णुः महान्, विष्णुः कनिष्ठः, ईश्वरः महान्, ईश्वरः वन्द्यः, वन्द्यः, विष्णुः निन्द्यः, अथवा विष्णुः वन्द्यः, ईश्वरः निन्द्यः। निन्द्यः इत्युक्ते निंदा करने योग्य, वंदन करने योग्य। एवं यदि भेदं पश्यति, तर्हि सा बुद्धिः अपि नामापराधे आगच्छति। तर्हि श्रीशेषयोर्भेदधीः, दोनों भेद बुद्धि रखते हैं तो कोई लाभ नहीं है। तदर्थं विष्णु सहस्र नाम्नि तदेव स्पष्टतया रुद्रः इति आगतम्, ईशः इत्यपि आगतं पूर्वं। बहु नामानि तत्र तत्र समानं भवति, तत्र भेदः नास्ति। द्वौ तत्र भेदः नास्ति इत्युक्ते तस्य गौरवे भेदः नास्ति, उसके गौरव में भेद नहीं है। यथा रूपे भेदः भवितुमर्हति, रूप में भेद हो सकता है, किंतु तेषां कार्यम् उत्कृष्टं निकृष्टम् इति नास्ति। विष्णोः कार्यम् उत्कृष्टम्, ईश्वरस्य कार्यं निकृष्टम् अस्ति इति अपि नास्ति। तर्हि
भेदबुद्धिः तत्र न भवेत्। अतः एव तत्र साक्षात् सहस्रनामसु विष्णोः कीर्तनं क्रियमाणमस्ति। तत्र रुद्रोऽपि तस्यैव नाममस्ति। विष्णोः एव नाम रुद्रः इति। अग्रे बहुशिराः, बभ्रुः इत्यादि नाम वयम् अग्रे पश्यामः। अक्षय महोदयः बहुकालानन्तरम् आगतः। प्रदीप महोदयः शृणोति, दीपशिखा भगिनी अपि शृणोति। तर्हि अवश्यम् अग्रज श्रूयते वा? सम्यक् अस्ति वा प्रयोगः? भवद्भिः उच्यन्ताम् इति प्रयोगः सम्यक् वा? एवं सम्यक् अस्ति। किमपि दर्शयामि वा? दर्शयतु अवश्यम्। तर्हि पश्य। ओ, काशीक्षेत्रे अवश्यम्। कदा गतवती? इदानीं तु कदाचित् मई मासस्य पूर्वे एव। रुद्रस्य रात्रिवादे स्मरणे कस्मिन् घाट् नाम किम् अस्ति? मणिकर्णिका नास्ति, तुलसी एतत्तु घाट, किम् अस्ति? तुलसी घाट, तुलसी तुलसी घाट् घट्टं। वा? अहं चिन्तितवान् एवम् अश्वमेध घाट् इति। अहं पूर्वं यदा काशीक्षेत्रम् अश्वमेधः आगतवान् अहं पूर्वं काशीक्षेत्रं यदा आगतवान् तत्र असीघाट्तः आरभ्य तत्र नमो घाट् पर्यन्तम् अहं पूर्वं वारणा घाट् अस्ति खलु, तावत् पर्यन्तम् अहं चलनं कृतवान् एकवारम्। उत्तमम्। अस्तु, वयमपि रुद्रस्य अस्ति घटिका स्मरणे इदानीम् अत्र आगतवन्तः। तत्र काशी में सभी पत्थर शिव है, एवं उक्तिः अस्ति। अवश्यम्। काशी और क्षेत्रे हर कदम अश्वमेध सर्वेपि यज्ञ। हाँ? किम्? और हर कदम अश्वमेध यज्ञ के समान है। ओहो, आपने तर्हि इतना चला भवती ना, इसके लिए बोल रहे। किं कारणं तत्र गतवती? किमपि व्याकरणस्य किमपि परीक्षा निमित्तं वा? हम्म? एवं परीक्षानिमित्तं गच्छति। वदतु पुनः, को विशेषः? इदानीं न किमपि, अद्य गङ्गास्नानं जातं, तदेव विशेषः। गङ्गास्नानं ह्यः अपि जातम्, अद्यापि जातम्। गङ्गास्नानं यदा कुर्मः तदा कस्यापि अस्माकं प्रियजनस्य कस्यापि नाम स्वीकृत्य यदि स्नानं कुर्मः तेभ्यः अपि पुण्यं भवति इति वदन्ति। कृतम् अग्रज। तर्हि चिन्ता मास्तु, अस्माकं मया तु कृता। सर्वेषां अवश्यम्। नाम स्वीकृत्य इतोपि सर्वेषां कृते 108 अष्टोत्तरशतं। हा? भवतः नाममपि नीतं, चिन्ता मास्तु। नास्ति, सर्वेषां नाम स्वीकरोतु अत्र विद्यमानानाम्। अवश्यं स्वीकृतम्। इतोपि इतोपि दशवारं सङ्कल्पं कृतं खलु। 20वारं स्नानं करोतु। इदानीं परिवर्तितं वस्त्राणि, तत्सैव न कर्तुं शक्नोमि, नो चेत् अवश्यम् आचमनं कर्तुं शक्नोमि चेत् तत्र पुनः करिष्यामि कदाचित् श्वः, तर्हि अवश्यम्। अस्तु, भवतु। अहं केवलं भवती यावत् गङ्गा स्नानं करोति तावत् उत्तममेव। का अस्ति भवत्या सह? कोऽपि अस्ति वा सह प्रयाणिकः अथवा सहवासी कोऽपि? एका भगिनी अस्ति, एका भगिनी। तस्याः किं अग्रज परिचयमस्ति? सा संस्कृतज्ञा अस्ति वा? पृच्छतु, सा संस्कृतपरीक्षाणि जानाति संस्कृतम्। हा, एवम् अवश्यम्। तस्याः नाम किं? शुभनामधेयं पृच्छतु। किमस्ति? मम नाम निशा राठौर। अहम् इन्दोर् नगरतः आगतवती।
भवतः नाम किम्? दीपशिखायाः परिचयः कथमस्ति? मम नाम प्रज्वलः। अच्छा, अहं तस् किमर्थं वदामि? तस्याः परिचयं कुत्र प्राप्तवती दीपशिखायाः? अहं अहं वदामि। अहं हम्म। संस्कृतभारती अन्तः मिलितवती। ओ, कुत्र कस्मिन् प्रदेशे? संवादशालायां संस्कृत वार्तालाप वार्तालाप अ, सम्भाषण कर्तुम् इच्छति, तो अहम् आगतवती तत् संवादशाला अन्तः हि दीपशिखा मम ओ, परिचय तत्र संवादशाला इत्युक्ते टेलिग्राम् द्वारा एव। मिलितवती। न टेलिग्राम न, हा? संवादशाला अन्तः। हा। किमासीत् अग्रज, अहं परीक्षार्थम् आगतवती खलु, तर्हि होटेल् मध्ये न अहं स्थितवती, अहं तत्रैव संवादशालायां प्रकोष्ठे स्थितवती। तर्हि सापि तत्र सत्रं स्वीकर्तुम् आगतवती आसीत्, तर्हि परिचयः जातः। तर्हि उत्तममस्ति। तथा तर्हि अस्ति। दीपशिखा कथम् अस्ति? तस्याः किमपि कोऽपि उत्तमस्वभावः अथवा किमपि तस्याः कृते किमपि अस्ति चेत् वदतु। बहुकालात् मम परिचिता अस्ति। स्वभावः कथमस्ति इति पृच्छति अग्रज। दीपशिखा कथमस्ति त्वं तस्याः? अस्तु, भवतु, समयः जातः अधुना दीपशिखा समापयामि। हा? हम्म। दीपशिखा एक मिनिट्। बहु सम्यक्, बहु सम्यक् स्वभावः अस्ति। मम स्वभावः तु बहु विचित्रः अस्ति। अहं सर्वे जनाः न अहं मिलिष्यामि, किञ्चित् जनाः मिलिष्यामि, जिसमें से एक दीपशिखा अस्ति। दीपशिखा बहु सम्यक् नेचर् अस्ति। अस्तु, सा उत्तमा अहं बालिका अस्ति। सम्पूर्णं पुनः मम सम्पूर्णं संस्कृतं न इदानीम् न आगच्छति, जानामि। किन्तु चिन्ता अहं नास्ति। प्रयासं करोमि। अस्तु, भवतु। भवती दीपशिखायाः सङ्गे भवतु। अस्माकं सङ्गे अपि भवतु। अहं मैसूरुनगरे एकस्यां संस्थायां कार्यं करोमि, भारतीयोगधाम इति। अ, तत्र आम्, अहं पठन् अस्मि। अध्यापनं करोमि, संस्कृत अध्यापनं। अ, अधुना अस्तु। प्रतिनित्यं वाइस् चाट् प्रचलति, सामान्यतया प्रतिनित्यं प्रचलति। इदं आम्, वर्षचतुष्टयात् टेलिग्राम् द्वारा एवं चलति। हम्म। अस्तु, भवतु, आम्। केवलं परिचयार्थं अहम् वदामि। हम्म। अहं टेलीग्राम नहीं चलाते, मतलब भवतु, टेलीग्राम न चालिष्यामि, नास्ति, भवती न चालिष्यति, चालयति, चिन्ता नास्ति, मा चालयतु। न किन्तु चालिष्यति। परिचयं दत्तवान्, किञ्चित् परिचयः तो भवेत् खलु, अस्माकम् अड्वर्टैस्मेण्ट् सर्वेपि अहम् परस्परं। इन्दोर्तः अहम् आगतवती, इन्दोर् MP मध्यप्रदेश। अस्तु, भवतु। मध्यप्रदेश इन्दोर नाम बहु प्रसिद्ध अस्ति। भवान् तो जानामि। सुने जानाति स्वच्छनगरम् अस्ति। भवती। स्वच्छनगरम् अस्ति हाँ, खलु बहु इन्दोर्। बहु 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 भारतस्य सुन्दरमस्ति। प्रसिद्धम्। अस्तु, भवतु। आम्, अधुना समापयामः चर्चां, पुनर्मिलामः। आमाम्। कृष्णार्पणमस्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीकृष्णार्पणमस्तु।